नवीन शर्मा इति। न्यायशास्त्रं पठितवान्। अत्र आचार्याः ह्यः भवद्भिः दृष्टं स्यात्। अत्र वाक्यार्थः उपस्थापितः। श्रीमन्तः अधिवक्तारः पुनश्च न्यायशास्त्रे विद्वांसः कृष्णन् महोदयाः। तैः सह यदा सम्पर्कः प्राप्तः तदा याज्ञवल्क्यस्मृतौ परिश्रमः विधेयः इति तैः मह्यं निवेदनं कृतम्। तदा अस्माभिः किञ्चित् गणं संस्थाप्य विशेषतः तत्र बिहार राज्ये न्यायालयस्य अधिपतयः सन्ति रमाकान्तशर्माणः, पुनः अत्रैव अधिवक्तारः अन्ये मुकुन्दन् वर्याः, पुनश्च कृष्णन् वर्याः, पुनश्च अहम् इति चतुर्भिः मिलित्वा यावत् सार्धवत्सरद्वयं यावत् याज्ञवल्क्यस्मृतौ व्यवहाराध्याये किञ्चित् किञ्चित् वयं यदा यदा समयः भवति तदा अस्माभिः चिन्तनं क्रियते। मया यद् याज्ञवल्क्यस्मृतौ यदस्ति अस्माकं ज्ञानानुसारेण तत्र उच्यते। तैश्च इदानीन्तन भारतीयसंविधाने यावान् अंशः तत्र तुलनायां सम्भवति तत्सर्वं तत्र चर्चारूपेण अस्माभिः क्रियते। अतः तथाविध चर्चारूपेणैव अत्रापि मया इदानीं वाक्यार्थः अत्र उपस्थाप्यते। तत्र याज्ञवल्क्यस्मृतौ किम् अस्ति, ग्रन्थस्वरूपं किं भवति, कथं भवति इति आदौ तत्र निवेद्यते। याज्ञवल्क्यस्मृतौ ग्रन्थस्वरूपं कथमस्ति इत्युक्तौ तत्र आचाराध्यायः, व्यवहाराध्यायः, प्रायश्चित्ताध्यायः इति त्रयः अध्यायाः तत्र सन्ति। तत्र आचाराध्याये अस्माभिः तत्र ब्रह्मचर्यं, गृहस्थाश्रमः, वानप्रस्थाश्रमः इत्यादि तत्र यः आचारः, संस्काराः इति यत् सर्वं तत्र आचाराध्याये प्रतिपाद्यते। क्षत्रियधर्माः, वैश्यधर्माः, पुनः राजधर्माः इति यत् सर्वम् आचाराध्याये प्रतिपाद्यते। व्यवहाराध्याये तावत् अस्माकं व्यवहारः नाम अत्र न्यायशास्त्रे उच्यते ज्ञानजनकशब्दप्रयोगः इति उच्यते। तथाविधव्यवहारः तनोच्यते। यदा विरोधः भवति, विरोधेन कथनं व्यवहारः इति अत्र मिताक्षरा पङ्क्तिः। नाम इयं मदीया भूमिः इति एकेन यदा उच्यते तद्विरोधेन अपरेण यदि शब्दप्रयोगः क्रियते तदा किं भवति इत्युक्तौ व्यवहारः जायते। तथा च अयमेव व्यवहारः, तत्र व्यवहारः इत्युक्ते विरोधेन कथनमेव व्यवहारः। प्रायश्चित्ताध्यायः कृतस्य कर्मणः किञ्चित् पापं यदि सम्भवति तर्हि पापनिवृत्त्यर्थम् अनुष्ठीयमानं यत् कर्म तत् प्रायश्चित्तम् इति उच्यते। तर्हि कस्य प्रायश्चित्तम् इत्यादि स्वरूपं तत्र प्रायश्चित्ताध्याये उक्तम्। तर्हि इमे त्रयः अध्यायाः तत्र ग्रन्थस्य मुख्यविषयाः भवन्ति। तत्र व्यवहाराध्याये तत्र व्यवहारः नाम सामान्यतः व्यवहारः इत्युक्तौ विरोधेन कथनम् इति उक्तं। विरोधेन कथनं यदा जातं ततः परं न्यायं प्राप्तुम् अस्माभिः किं सोपानम् अवलम्बनीयम् इति सामान्यतः तत्र यः किञ्चित् प्रक्रियादिकम् उच्यते तत् साधारणव्यवहारमातृकाप्रकरणे उच्यते। तत्रापि अपवादः यदि भवति तर्हि असाधारणव्यवहारमातृकाप्रकरणे उच्यते। पुनः ऋणादानादि आरभ्य प्रकीर्णकप्रकरणान्तभागः आहत्य 24 अथवा मतभेदेन 25 व्यवहाराः भवन्ति। तत्सर्वं व्यवहाराध्याये
क्रमशः तत्र निरूपिताः भवन्ति। इदानीं व्यवहारस्य निरूपणम् अत्यावश्यकं वा इति चेत् अवश्यम् आवश्यकम्। अन्यथा किं भविष्यति इति मिताक्षरग्रन्थकारेण विज्ञानयोगेश्वरेण तत्र प्रतिपाद्यते। अभिषेकादिगुणयुक्तस्य राज्ञः प्रजापालनं परमो धर्मः, तच्च दुष्टनिग्रहमन्त्रेण न भवति। दुष्टपरिज्ञानञ्च व्यवहारदर्शनमन्तरेण नैव सम्भवति। अतः व्यवहारदर्शनम् अहरः कर्तव्यम् इति तत्र स्मृतिरपि वर्तते। व्यवहारान् स्वयं पश्येत् सभ्यैः परिवृतोऽन्वहम् इति। प्रतिदिनं राज्ञा अद्यतन ग्रामस्य वा अथवा स्वराज्ये विद्यमान व्यवहारः अवश्यं राज्ञा द्रष्टव्यः। तद् मुख्यं कर्म भवति राज्ञः। अन्यथा दुष्टाः प्रतिदिनं वर्धन्ते, तेन च अस्माकं जनसमूहस्य महती हानिर्भविष्यति। तच्च व्यवहारः कीदृशः, कतिविधः, कथञ्च इति इतः परं व्यवहाराध्याये निरूप्यते इति व्यवहाराध्यायः अर्थः। अपि च राज्ञः इदं मुख्यं कर्म अस्ति। यः बध्यः सः एव बद्धव्यः राज्ञा, यः तावत् अबध्यः सः प्रमोचनीयः। विपरीतं क्रियते चेत् राज्ञः महत्पापं सम्भवति। अबध्यं यश्च बध्नाति, बद्धं यश्च विप्रमुञ्चति, अप्राप्तव्यवहारञ्च सः राजा अवश्यम् उत्तमं दमं प्राप्यः। राज्ञः महती हानिर्भविष्यति। अतः व्यवहारनिरूपणम् अत्यावश्यकमिति अत्र संगतिः। अनन्तरं मया अत्र किं किं प्रस्तूयन्ते विषयाः इति चेत् तत्र साधारणव्यवहारमातृकाप्रकरणे आहत्य 8 श्लोकाः सन्ति। तैः श्लोकैः के विषयाः प्रतिपादिताः इति एकम्। पुनश्च व्यवहार अंगानि 4 सन्ति, तानि कानि? तत्र व्यवहार अंगेषु अन्यतमम् अस्ति उत्तरम् इति कश्चन किञ्चित् अङ्गं। तस्य लक्षणं, तस्य विभागः अत्र उच्यते। पुनश्च उत्तराणां प्रभेदः, तत् एकैकस्य उदाहरणं किं भवितुमर्हति इति। उत्तरे प्राप्ते केन किं निरूपणीयं भवति इति इमे अंशाः अस्यां संगोष्ठ्यां मया इदानीम् अत्र उपस्थाप्यते। क्रमशः पश्यामः। अत्र आदौ 8 श्लोकाः तत्र उक्ताः इति मया उक्तम्। प्रथमश्लोकस्य सारांशः अयमस्ति। व्यवहारान् नृपः पश्येत् विद्वद्भिर्ब्राह्मणैः सह इति अस्ति। धर्मशास्त्रानुसारेण क्रोधलोभविवर्जितः इति तत्र प्रथमश्लोकः अयम् एतादृशः वर्तते। सारांशः अयमेव। धर्मशास्त्रानुसारेण तत्राह धर्मः कश्चन बोधितः, शास्त्रेण बोधितं स्यात्। ते तत्शास्त्रानुसारेण पक्षपातरहितः सन् क्रोधो वा लोभो वा भयं वा एतद् क्रोधलोभविवर्जितः नृपः ब्राह्मणैः सह नाम तत्रापि धर्मज्ञाः श्रुताध्ययनसम्पन्नाः तत्र किं लोभादिरहिताः ये ब्राह्मणाः, तैः सह राजा व्यवहारं पश्येत् इति प्रथमश्लोकस्य अर्थः। द्वितीयश्लोकस्य अयमर्थः। धर्मज्ञाः सत्यवादिनः रिपौ मित्रे च ये समाः भवन्ति तथाविधाः तत्र सभायां भवेयुः। तथाविध सभामण्डली राज्ञा सम्पादनीया वर्तते। तत्र क्रोधो वा लोभो वा पुनः रिपौ मित्रे च पक्षपातिनः तथाविधाः सभ्याः नैव भवेयुः। धर्मज्ञाः सत्यवादिनः इत्यादि विशेषण आक्रान्ताः सदस्याः तत्र सभायां यथा भवेयुः तथा राज्ञा सम्पादनीयमस्ति इति तत्र द्वितीयश्लोकेन प्रतिपादितम्। तृतीयश्लोकः वर्तते। तत्र यदा राज्ञा युद्धादि कार्यान्तरवशात्
तत्र व्यवहारः द्रष्टुं न शक्यते तदा व्यवहारः द्रष्टुं न शक्यते इति कृत्वा तथैव त्यक्त्वा न गन्तव्यं स्वराज्यं दुःखाः कदाचित् वर्धिष्यन्ति अतः तदा तस्मिन् समये व्यवहारं द्रष्टुं राज्ञः स्वस्थाने कश्चन नियोक्तव्यः सः कीदृशः भवेत् इत्युक्तौ सर्वधर्मविद् ब्राह्मणः भवेत् सभ्यैः सह सः नियोक्तव्यः इति तत्र प्रतिपाद्यते। तो आ जाएंगे अध्यापक अनन्तरं कल आएंगे आ जाएंगे ना तो अपना करेंगे नहीं इदानीं यतावता आपने कब राजा व्यवहारं पश्येत् तत्र सभामण्डली कथं भवेत् पुनश्च राज्ञा यदा व्यवहारः द्रष्टुं न शक्यते तदा कः व्यवहारं पश्येत् इत्यादि विषये श्लोकत्रयेण उक्तम्। इतः परं व्यवहारः कदा आरभ्यते इति चेत् यदि सभ्याः रागात् वा लोभात् वा स्मृतिविरुद्धं व्यवहारं सम्पादितवन्तः अथवा व्यवहारं कृतवन्तः तदा राज्ञा ते सभ्याः दण्डनीयाः भवन्ति। तादृशाः सभामण्डल्याम् अथवा सदस्याः नैव भवितुमर्हन्ति तथाविधाः द्विगुणं तत्र दमं दण्डनीयाः भवन्ति इति तत्र प्रतिपादितम्। अनन्तरं पञ्चमश्लोकः कदा व्यवहारः आरभ्यते इति चेत् यदा स्मृतिविरुद्धः वा आचारविरुद्धो वा मार्गः अन्यैः आश्रितः तदा व्यवहारः आरभ्यते। इदानीम् उदाहरणार्थं वस्तुतः मदीया भूमिः वर्तते तत्र एकेन आगत्य इयं मदीया भूमिः इति आगत्य कलहं करोति चेत् तदा मया किं कर्तव्यं वस्तुतः मदीया भूमिः अस्ति चेत् अहं गत्वा राज्ञः सकाशे अथवा राज्ञा नियुक्तः तस्य नाम प्राग्विवाकः इति उच्यते। तथाविध प्राग्विवाकाय वा समस्यां यदि अहम् आवेदयामि तदा अवश्यं व्यवहारः आरभ्यते इति अयमेव व्यवहारः। व्यवहारस्य पदं व्यवहारपदं नाम व्यवहारं मूलम् एतदेव भवति। स्मृति आचारविरुद्धमार्गेण अहं वञ्चितश्चेत् वञ्चितस्यां तर्हि अवश्यं तदा व्यवहारः आरभ्यते इति पञ्चमश्लोकेन प्रतिपादितम्। पीटना होता है तो कर अनन्तरं यदि मारने का अर्थ जहाँ इतः परं राज्ञः सकाशे मया निवेदितं तथा राज्ञा किं कर्तव्यम् इति चेत् अहं निवेदितवान् अहम् अर्थी इति अत्र शब्दः प्रयुज्यते। अहम् अर्थी किमर्थम् इत्युक्तौ मम न्यायः अपेक्षते इति मया प्रार्थ्यते अतः अहम् अर्थी भवामि। इदानीं राज्ञा किं क्रियते इत्युक्तौ प्रत्यर्थी यः अस्ति तस्य आनयनार्थं तत्र स्वसेवकान् राजा प्रेषयिष्यति तदा सः आगच्छति प्रत्यर्थिनः पुरतः मया लिखित्वा दातव्यं किं मम भूमिः इयमस्ति अस्मिन् मासि मया क्रीतम् अस्मिन् संवत्सरे मया कृतम् अस्मिन् पक्षे मया कृतम् अस्मिन् अहनि मया क्रीतम् एतत् स्थानम् एवमस्ति अत्र मम पार्श्वे एतत् भूमेः पार्श्वे एते निवसन्ति ज्येष्ठाः मम प्रार्थनीयं वस्तु अस्ति एतावत् परिमिता भूमिः तादृश भूमेः जातिविशेषः कीदृशी भूमिः सा तस्याः भूमेः आकारः कीदृशः इति सर्वं मया पत्ररूपेण विलिख्य तथा तदपि प्रत्यर्थिनः पुरतः विलिख्य मया समर्पणीयमस्ति। इदानीं अर्थिना लिखितं खलु तत्सर्वं कस्य पुरतः मया लिखित्वा दत्तं प्रत्यर्थिनः पुरतः मया लिखित्वा दत्तम्। इदानीं प्रत्यर्थिनः तत्सर्वं ज्ञात्वा मया वस्तुतः मम इयं भूमिः इति किमपि वा उत्तरं तेन दातव्यम् अथवा अयं मम विषये आरोपयति इति किमपि उत्तरं विलिख्य दातव्यं भवति। किमस्ति अभिप्रायः प्रत्यर्थिनः यः अभिप्रायः अस्ति तत्सर्वं विलिख्य दातव्यं भवति। इतः परं यदा विलिख्य दीयते तदा उत्तरानुसारेण निरूपणं भवति क्रियानिरूपणं भवति। इतः प्रूफ्
इति अस्माभिः यदुच्यते प्रूफ् प्रदर्शनीयं भवति। तद् उत्तरानुसारेण अर्थिनः वा प्रत्यर्थिनः वा कार्यं भविष्यति। तत्सर्वम् इतः परं वयं पठामः। तद् यदि तद् क्रियानिरूपणं सम्यक् अस्ति, प्रामाणिकमस्ति चेत् तर्हि तत्पक्षे जयः। यदि अप्रामाणिकमस्ति तर्हि तत्पक्षे पराजयः इति एवं रीत्या अष्टभिः श्लोकैः अत्र विषयः प्रतिपादितः। इदानीं चतुष्पाद् व्यवहारः इति नाम अस्य। तत्र व्यवहारान् नृपः इति प्रथमश्लोकेन प्रतिपादितः यः व्यवहारः तस्य अङ्गानि चत्वारि भवन्ति। एकैकस्मिन् विवादे ऋणादाने वा तत्र साक्षिप्रकरणे वा किमपि वा भवतु, एकैकस्मिन् विवादे तत्र चत्वारः पादाः भवन्ति। तत्र प्रथमपादः भवति भाषापादः। भाषा इत्युक्तौ अभियोगः, पूर्वपक्षः इति उच्यते। तदपि पूर्वपक्षः कस्य पुरतः लेखनीयं? प्रत्यर्थिनः पुरतः लेखनीयं भवति। सः अंशः प्रथमपादः भवति। द्वितीयः अंशः अस्ति श्रुतार्थस्य उत्तरं लेख्यम् इति उत्तरपादः। श्रुतार्थस्य उत्तरं लेख्यम् इति येन प्रत्यर्थिना पूर्वपक्षः श्रुतः तस्य उत्तरं लेखनीयं भवति। अयमेव पादः उत्तरपादः इति उच्यते। ततः परम् उत्तरानुसारेण क्रिया नाम प्रूफ्, तत् निरूपणपादः क्रियापादः इति नाम्ना व्यवह्रियते। सः तृतीयः अंशः। क्रिया यदि सम्यक् अस्ति, प्रामाणिकी क्रिया भवति, तत्र प्रूफ् एविडेन्स् यत् सर्वं प्रामाणिकम् अस्ति चेत् तर्हि साध्यनिर्णयः जायते, नाम जयः जायते। यदि क्रियानिर्णयः क्रिया अप्रामाणिकी वर्तते तर्हि साध्यस्य निर्णयो न भवति, पराजयः एव भवति। जय पराजयलक्षणः पादः चतुर्थपादः इत्युच्यते। एतदेव व्यवहारस्य चत्वारि अङ्गानि भवन्ति। अत एव यद् चतुष्पाद् व्यवहारः इति अस्य नाम। इतः परम् अस्माकं मुख्यः विषयः वर्तते, एतदेव अहं निरूपयितुम् इच्छामि। तत्र भाषापादः पूर्वपक्षपादः इति प्रथमं। द्वितीयमस्ति उत्तरपादः। उत्तरं कीदृशं भवितुमर्हति इति चेत् चतुर्विधानि उत्तराणि भवन्ति। उत्तरं नाम किम् इति चेत् इदानीं कश्चित् आक्षेपति मम उपरि, मदीया भूमिम् अयं स्वीकृतवान्, मया न इति उच्यते। न इति निराकरणप्रतिपादकं वचनं यदस्ति तद् उत्तरम् इति उच्यते। इदं च उत्तरं चतुर्विधं भवति। सम्प्रतिपत्तिलक्षणं, मिथ्यालक्षणं, प्रत्यवस्कन्धलक्षणं, प्राङ्न्यायलक्षणम् इति चतुर्विधम् उत्तरं भवति। तत्र सम्प्रतिपत्ति उत्तरस्य इदं लक्षणं भवति अभियोगः। अभियोगः नाम कंप्लेंट। यदा अहम् इदानीम् अत्र कश्चन श्रीरामः इति वर्तते, तस्य उपरि अहं कंप्लेंट दास्यामि, मत्सकाशात् अयं सुवर्णं गृहीतवान्, एतावत्पर्यन्तं सः न दत्तवान् इति मया कश्चन अभियोगः श्रीरामस्य उपरि मया यदा आरोप्यते, तदा सः राज्ञः पुरतः किम् उत्तरं ददाति? सत्यं मया स्वीकृतं, तत्सकाशात् एतेषां महाभागानां सकाशात् मया सुवर्णं स्वीकृतमेव इति यदि अङ्गीकरोति, एतादृश अङ्गीकरणलक्षणम् उत्तरं यदस्ति तद् सम्प्रतिपत्तिलक्षणम् उत्तरम् इति उच्यते। अत्र कश्चन आक्षेपः नाम कश्चन विचारः क्रियते, भोः उत्तरं नाम निराकरणप्रतिपादकं वचनम् उत्तरम् इति उक्तम्, इदानीं सम्प्रतिपत्तिलक्षणम् उत्तरम् इति भवता उच्यते। सम्प्रतिपत्तेः उत्तरत्वं कथं? निराकरणप्रतिपादकत्वमेव नास्ति इति चेत् तत्र उच्यते सम्प्रतिपत्त्या तावत् साध्यत्वेन अर्थिना उपदिष्टः यः पक्षः सः सिद्धः वर्तते इति कृत्वा सिद्धं साध्याय नोपदिश्यते इति न्यायेन सम्प्रतिपत्तेः साध्यत्वं निराकृतं। नाम सम्प्रतिपत्तिलक्षण
उत्तरेण साध्यं यथा न्यायशास्त्रेपि उच्यते अनुमितिं प्रति सिद्धिः प्रतिबन्धिका इति यदा वयं कथयामः सिद्धिः नाम किं विषयः ज्ञातः इति अर्थः अनुमितौ विधेयत्वं नाम किम् अज्ञातत्वम् इत्यर्थः यदि सिद्धिः वर्तते तदा अनुमितिर्नैव भविष्यति विधेयत्वमेव न भवति तर्हि विधेयत्वं निराकृतं भवति तथैव अत्रापि सम्प्रतिपत्ति उत्तरलक्षणेन किं साध्यत्वं निराकृतं भवति इति कृत्वा निराकरणप्रतिपादकत्वं सम्प्रतिपत्तिलक्षणस्य उत्तरस्यापि आगतम् इति कृत्वा सम्प्रतिपत्तिलक्षणम् उत्तरं भवितुमर्हति इति तत्र अयं विशेषः अंशः अस्माभिः अवगन्तव्यः अत्र मिताक्षराकारेण प्रतिपादितः वर्तते। इतः परं द्वितीयम् उत्तरमस्ति मिथ्या। यद् मिथ्या एव चतुर्विधमस्ति। इदानीम् अहं श्रीरामस्य उपरि एव अयं मत्सकाशात् सुवर्णं स्वीकृतवान् इति यदि अहं कथयामि राज्ञः पुरतः तदा श्रीरामः कथयति मिथ्या इति नाङ्गीकरोमि अहं सः मिथ्या कथयति इति श्रीरामः कथयति। अथवा अयं सन्दर्भः मया नैव ज्ञायते तत् नाभिजानामि इति। अथवा एतैः काञ्चीपुरे अस्मिन् समये दत्तमिति उच्यते तस्मिन् समये अहं नैव आसं काञ्चीपुरे तर्हि अहं कथं स्वीकरोमि इति सः कथयति। अनन्तरम् अजातश्च अस्मि तत्काले यदा एतैः मत्सकाशे सुवर्णं दत्तमिति उच्यते तदा मम जन्म एव नाभूत् इति एतादृश उत्तराणि मिथ्या उत्तरेषु अन्तर्भवन्ति। एकैकमपि पश्यामः उदाहरणं सम्यक् अत्र प्रतिपाद्यते। इदानीं प्रथमम् उत्तरं यदि अस्माभिः उक्तं सम्प्रतिपत्तिलक्षणम् उत्तरं तदाविध उत्तरं यदि प्राप्यते केनापि प्रूफ् न प्रदर्शनीयं। किमर्थं सः अङ्गीकृतवान् प्रतिपक्षी प्रत्यर्थी यः अस्ति अहं स्वीकृतवान् इति अङ्गीकरोति सः। अङ्गीकरणानन्तरं कदा दास्यति किञ्चित् कालः दीयते तावदेव प्रूफ् इत्यादिकं निरूपणीयम् इति नास्ति। परन्तु मिथ्या इति यदा कथयति उदाहरणं मत्सकाशात् अयं सुवर्णं गृहीतवान् इति अहं यदा कथयामि तदा उत्तरं तेन प्रत्यर्थिना दीयते मिथ्या इति दीयते। तर्हि केन क्रिया निरूपणीया प्रूफ् केन प्रदर्शनीयम् इत्युक्तौ यः अयम् अभियोगं दत्तवान् अर्थी यः वर्तते स एव अत्र निरूपयेत् दत्तमिति। तर्हि अत्र मिथ्या इति उत्तरे प्राप्ते केन निरूपणीया इत्युक्तौ पूर्ववादिना एव क्रिया निरूपणीया भवति। तृतीयम् उत्तरमस्ति कारणमिति उत्तरं। तत्र अभियोगः वर्तते मत्सकाशात् अयं सुवर्णं गृहीतवान् इति उत्तरम् इति अभियोगः कंप्लेंट। तदा तेन उत्तरं रिप्लै एवं क्रियते सत्यं गृहीतं मया पुनः दत्तं खलु इति वा अथवा सः दत्तवान् परन्तु सः दानरूपेणैव तेन दत्तवान् अतः मया किमर्थं पुनः दातव्यं भवति इति एतादृशम् उत्तरं यदि कथयिष्यति तर्हि केन तदा प्रूफ् प्रदर्शनीयम् इत्युक्तौ कारणोत्तरं यः उक्तवान् सत्यं मया गृहीतं पुनः दत्तम् इति यः कथयति अथवा तेन दत्तं परन्तु दानरूपेण दत्तम् इति यः कथयति तेनैव क्रिया निरूपणीया भवति। तथा दत्तम् इत्यत्र प्रमाणं तेनैव प्रदर्शनीयं भवति। तर्हि कारणोत्तरे प्राप्ते प्रत्यर्थिना इयं क्रिया प्रदर्शनीया भवति। प्रान्यायः अत्र अभियोगः अयमेव मत्सकाशात् अयं सुवर्णं गृहीतवान् इति। तदा सः प्रत्यर्थी कथयति भोः अयम् अभियोगः मया पूर्वमेव प्राप्तः परन्तु पूर्वमेव मया न्यायालये अस्मिन् विषये अहं जितः अस्मि व्यवहारमार्गेण अहं जितः अस्मि
पुनः अनेन अभियोगः पुनः पुनः मदुपरि अनेन स्थाप्यते इति यदा उत्तरम् उच्यते एतादृश उत्तरं प्राङ्न्यायः इति उच्यते। तदा केन एतादृश उत्तरे प्राप्ते केन प्रूफ् प्रदर्शनीयम् इत्युक्तौ प्राङ्न्यायः प्राप्तमिति यत् प्रमाणं दीयते खलु कोर्ट् मध्ये न्यायालये अनेन अस्मिन् विषये जितः इति प्रूफ् दीयते खलु तद् तेन सब्मिट् कर्तव्यं तद् तत्र समर्पणीयं भवति। तथाविध क्रिया केन कर्तव्या इत्युक्तौ प्रत्यर्थिना एव कर्तव्या इति अत्र उत्तराणि चतुर्विधानि भवन्ति। अत्र संग्रहेण मया यदुक्तं संग्रहेण एकवारम् अत्र पठ्यते। यदा प्रत्यर्थिना उत्तरम् अर्थिनः पुरतः लिखित्वा दीयते तदा तेन साध्यवता सद्यः एव यद् प्रतिज्ञातः अर्थः तत्साधनीभूता क्रिया निरूपणीया भवति। इयं क्रिया क्वचित् उत्तरे आवश्यकी क्वचित् च नावश्यकी। कुत्र नावश्यकी इत्युक्तौ सम्प्रतिपत्तौ उत्तरे कस्यापि क्रिया नापेक्षते। क्रिया नाम प्रूफ् प्रदर्शनं कस्यापि नापेक्षते। यदि मिथ्यारूपम् उत्तरं प्रत्यर्थी ददाति तर्हि सद्यः एव अर्थी तत्साधनं प्रमाणं प्रदर्शयेत्। यदि कारणम् अथवा प्राङ्न्यायः इति उत्तरं प्रत्यर्थी ददाति चेत् तर्हि प्रत्यर्थी एव दत्तस्य उत्तरस्य साधनं प्रमाणं प्रदर्शयेत्। एतत् प्रतिज्ञातार्थ साधनं व्यापारः एव अत्र क्रिया प्रूफ् इति अस्माभिः व्यवह्रियते इति एतावत्पर्यन्तम् अत्र उत्तरम् इति स्वरूपं निरूपितं। मया अत्र अस्माकं मित्रमणयः सन्ति कृष्णन् वर्याः तानहम् अत्र पृच्छामि एतादृशव्यापारः इदानीमपि न्यायालये तत्र प्रचलति वा एवम् उत्तरविशेषे प्राप्ते एवं निरूपणीयम् इति सम्भवति वा इति भवन्तः अत्र उपस्थापयन्तु। धन्यवादः। सत्यमुक्तं सत्यम् अभिहितं भवद्भिः यत् इदानीमपि न्यायालयेषु वा आर्बिट्रेशन् मध्ये यत्रापि विवादानां सम्पादनं क्रियते तत्र प्रायः अयमेव क्रमः दृश्यते। क्रमः नाम प्रथमं तत्र केनापि अर्थिना स्वपक्षः उपस्थापनीयः, तत्र स्पष्टतया पक्षस्य उल्लेखः करणीयः। सः तु इदानीं ये नियमाः अत्र प्रदर्शिताः विद्यन्ते शास्त्रे कदाचित् अस्माकम् अनुसरणीयाः अपि भवन्ति। अद्यतनकाले सर्वमपि अनुसृतम् इति न दृश्यते, तत्र त्रुटयः दृश्यन्ते। अत्र ये परिष्कृताः नियमाः दर्शिताः शास्त्रे कथं प्लेंट लिखितं भवेत्, ड्राफ्टिंग ऑफ प्लीडिंग्स इति सर्वत्र अस्माभिः यत् इदानीं पाश्चात्य पुस्तकानि पठ्यन्ते तत्र नूनम् अस्य शास्त्रस्य नियमाः अपि अस्माभिः संयोक्तुं शक्यन्ते इति अनुभूयते एव। पुनः अत्र उत्तरे कृते सति के कथं बर्डन ऑफ प्रूफ अस्माभिः बर्डन ऑफ प्रूफ इति उच्यते, केन तस्य स्व क्रिया केन दर्शनीया, केन प्रूफ केन प्रमाणं दर्शनीयम् इति यः प्रश्नः जायते बर्डन ऑफ प्रूफ इत्यत्र अत्र ये नियमाः दत्ताः सन्ति अस्माभिः समीचीनतया तत्र प्रयोक्तुं शक्यन्ते। इदानीमपि इदानीन्तन कोर्ट मध्ये भवतु आर्बिट्रेशन् मध्ये भवतु इमे नियमाः अस्माकं प्रयोक्तव्याः एव भवन्ति। पुनश्च कदाचित् भवता यदुक्तम् आरम्भे एव यत् राज्ञा स्वयमेव व्यवहारः द्रष्टव्यः इति, तत्रापि कदाचित् अस्माभिः विचारयितुं शक्यते। यतोहि इदानीं भवति एक्सिक्यूटिव् जुडिशियरी लेजिस्लेटिव् इति तत्र अङ्गत्रयं वर्तते। तत्र शास्त्रे तु इदं विहितं वर्तते यत् यः कार्यं पश्यति, यः प्रजापालन अधिकृतः वर्तते नृपः, तेनैव व्यवहारः अपि द्रष्टव्यः इति नियमः दत्तः अस्ति इति अस्माभिः विचारयितुं शक्यते। अयं नियमः अस्माकं कृते कथं तत्र लाभकरः भवति इति वा इति अस्माभिः विचारयितुं शक्यते। पुनः इदमपि अस्माभिः विचारणीयं यत् यत् व्यवहारेषु व्यवहारसभासु इदानीं यद् भवद्भिः उक्तं तत्र साक्षात् अर्थिना प्रत्यर्थिना वा स्वपक्षः तत्र उपस्थाप्यते। इदानीं किम् अस्ति नाम सर्वं प्लीडर् द्वारा, अड्वकेट् द्वारा
प्रोफेशनल प्लीडर द्वारा एव सर्वं भवति साक्षात् तथा न भवति यथा इदानीं निरूपितं वर्तते सभासु इदमपि अस्माभिः अत्र अस्माकम् इतिहासे ब्रिटिश अस्माकं तु सर्वं कामन् लॉ अस्ति ब्रिटिश लॉ अस्ति इतिहासे दृश्यते चेत् एतद् विचारणीयं यत् सार्धशतवर्षेभ्यः प्राक् इंग्लैंड मध्ये अपि प्लीडर व्यवस्था नासीत् सर्वैः साक्षात् एव स्व तत्र पक्षः उपस्थापनीयः भवति येन यः मध्यस्थः अस्ति जड्ज् अस्ति तस्य तत्र अपरोक्षतया तत्र ज्ञानं भवति नाम विवादस्य ज्ञानं भवति इदानीं किञ्चित् परोक्षत्वं भवति नाम कश्चित् मध्यभूतः प्लीडर आगच्छति तद्वशात् कदाचित् विलम्बः भवति वा कदाचित् इनफिशियन्सी भवति वा इत्यपि अस्माभिः विचारयितुं शक्यते अत्र सभायाः वर्णनं श्रुत्वा तो सर्वम् अस्माकं कदाचित् साक्षात् वा कदाचित् विचार अर्हतया वा अस्माकं उपयोगकरमेव अस्ति इति मम अभिप्रायः। समीचीनं बहु धन्यवादाः। इतः परम् एतावत्पर्यन्तम् उत्तरस्वरूपं दृष्टं सम्प्रतिपत्तिः मिथ्या कारणं प्राङ्न्यायः इति। उत्तरनिवेदनकाले उत्तर आभासाः न भवेयुः यथा अस्माभिः न्यायशास्त्रेपि अनुमितिजनक व्याप्तिज्ञाने विषयीभूत व्याप्तिः सम्यक् शुद्धा भवेत्। तत्र व्याप्ति आभासो वा पक्षधर्मता आभासो वा यदि स्यात् सः हेतुः हेत्वाभासः इति उच्यते। तथैव उत्तरवत् प्रतीयते परन्तु उत्तरं न भवति तत् तथाविधम् उत्तरं स्वीकरण अर्हं न भवति। कीदृशम् उत्तरम् इति एकैकस्यापि उदाहरणं तत्र मिताक्षराकारेण सम्यक् प्रदर्शितं तद् अत्र भवतां पुरतः अहं प्रदर्शयितुम् इच्छामि। तत्र प्रथमतः सन्दिग्धम् उत्तरं न दातव्यम्। किम् इति चेत् मया एवम् अभियोगः क्रियते। किम् अभियोगः? श्रीरामेण सुवर्णशतं स्वीकृतं पुनः न प्रतिदत्तम् इति मया यदा उच्यते सत्यं गृहीतं परन्तु सुवर्णशतं गृहीतं वा मासशतं गृहीतं वा इति न जाने इति उत्तरं लिखित्वा न दातव्यम्। तथाविध उत्तरं स्वीकरण अर्हं न भवति। एवमेव प्रकृतात् अन्यत् उत्तरमपि न दातव्यम्। यथा मया सुवर्णशताभियोगः मया यदा क्रियते सः अन्यदेव पणकशतम् अथवा पणशतम् अहं स्वीकृतवान् इति अन्यदेव लिखित्वा ददाति चेत् तथाविध उत्तरं न गण्यते। अत्र न्यायालये न गण्यते। पुनः अत्यल्पम् उत्तरं सुवर्णशत अभियोगे पञ्च सुवर्णानि एव मया स्वीकृतानि इति उत्तरं दीयते चेत् तदपि स्वीकरणार्हं न भवति। एवमेव अतिभूरि सुवर्णशतं स्वीकृतम् इति मया यदा अभियोगः क्रियते तदा सः अहं 200 सुवर्णं स्वीकृतवान् 500 सुवर्णं स्वीकृतवान् इति उत्तरं दीयते चेत् तद् उत्तरम् अतिभूरि उत्तरं तदपि स्वीकरणयोग्यम् उत्तरं न भवति। एवमेव पक्ष एकदेशव्यापी इदानीं मया श्रीरामः मत्सकाशात् हिरण्यं वस्त्रं वाहनं गृहं यत् सर्वं स्वीकृतवान् परन्तु किमपि न दत्तवान् इति अहं यदा अहं मया अभियोगः क्रियते तदा सः कथयति हिरण्यं गृहीतम् अन्यत् सर्वं मया न गृहीतम् इति यदा कथयिष्यति तद् पक्ष एकदेशव्यापी उत्तरम् इति उच्यते। तथाविधम् उत्तरमपि स्वीकरणयोग्यं न भवति। एवमेव व्यस्तपदम् उत्तरं मया ऋणादान अभियोगः मया क्रियते तदा सः सुवर्णशत अभियोगे अनेन अहं ताडितः इति मया एतावदेव अभियोगः कृतः अनेन सुवर्णशतं स्वीकृतम् इति सः किं कथयति अनेन अहं ताडितः इति उत्तरं विलिख्य ददाति। तथाविधम् उत्तरं स्वीकरणयोग्यं न भवति। एवमेव अव्यापी नाम सम्यक् प्रपूर्य
न दत्तं चेत् तद् अव्यापि उत्तरम् इति उच्यते। उदाहरणं देशः वा स्थानं वा यत्सर्वं न लिखितं तथाविधम् उत्तरम् अव्यापि उत्तरम् इति उच्यते। यथा मध्यदेशे वाराणस्यां पूर्वस्यां दिशि क्षेत्रम् अनेन अपहृतम् इति मया सम्यक् स्पष्टतया अभियोगः क्रियते, तदा सः क्षेत्रम् अपहृतम् इति तावदेव उत्तरं लिखति चेत् तथाविधम् उत्तरं स्वीकरणयोग्यं न भवति। एवमेव निगूढार्थम् उत्तरं, यथा सुवर्णशत अभियोगः मया कृतः, किम् अहमेव अस्मै धारयामि वा, मयैव दातव्यं भवति वा इति अन्यः अपि ददातु इति एवं रीत्या सूचयति चेत् तथाविधम् उत्तरं निगूढार्थम् उत्तरं भवति। अनन्तरम् आकुलम् इति किञ्चित् उत्तरं परस्परविरुद्धं भवति। पूर्वम् एकम् उच्यते, अनन्तरम् एकम् उच्यते, तथाविधम् उत्तरं भवति आकुलम् उत्तरं। यथा अनेन सुवर्णशतं स्वीकृतम् इति मया अभियोगः क्रियते, तदा सत्यं गृहीतं, परन्तु अहं तावत् अधमर्णो न भवामि इति कथयति चेत् कथं विरोधः एव। स्वीकृतं चेत् अधमर्णः एव सः कथयति अहं स्वीकृतवान्, परन्तु अहं न धारयामि, अहम् एतद् दातुं दातव्यम् इति नास्ति, अहम् अधमर्णो न भवामि इति एतादृशम् उत्तरं लिखति चेत् तद् आकुलम् उत्तरम् इति कथयति। अनन्तरं व्याख्यागम्यं, स्पष्टतया व्याख्यां विनैव यथा अवगच्छन्ति तथाविधम् उत्तरं लेखनीयं, परन्तु व्याख्यां कृत्वैव उत्तरस्य अर्थः अनुसन्धेयः चेत् तथाविधम् उत्तरं न गण्यते इति कथयति। यथा सुवर्णशतम् अनेन स्वीकृतं पितृऋण अभियोगे पित्रा सुवर्णशतं स्वीकृतम् इति मया यदा उच्यते तदा पुत्रेण एवम् उच्यते, गृहीतशतवचनात् सुवर्णानां पितुर्न जानामि इति लिखित्वा ददाति। अस्य अन्वयः अस्माभिः करणीयः। गृहीतशतस्य पितुः वचनात् सुवर्णानां शतं गृहीतमिति न जानामि इति एवं रीत्या अस्माभिरेव योजनं कृत्वा तत्र अर्थः अवगन्तव्यश्चेत् तथाविधम् उत्तरं समीचीनं नास्ति इति उच्यते। अनन्तरम् असारं नाम न्यायविरुद्धम् इत्यर्थः। यथा सुवर्णशतम् अनेन वृद्ध्या गृहीतं, वृद्धिरेव दत्ता न मूलम् इति मया यदा अभियोगः क्रियते तदा सत्यं मया वृद्धिः दत्ता, परन्तु मूलं मया तु न गृहीतं खलु, किमर्थं मया मूलं दातव्यम् इति यदि उत्तरं विलिख्य ददाति तथाविधम् उत्तरम् असारम् उत्तरं, न्यायविरुद्धम् उत्तरम् इति उच्यते। एतदेव कात्यायनेन स्पष्टतया श्लोकरूपेण उक्तं, सन्दिग्धम् अन्यत् प्रकृत अत्यल्पम् अतिभूरि च पक्ष एकदेश व्यापी अन्यत् तथा नैव उत्तरं भवेत्। यत् व्यस्तपदम् अव्यापी निगूढार्थं तथा आकुलं व्याख्यागम्यम् असारं च न उत्तरं स्वार्थसिद्धये। यदि प्रतिज्ञातार्थ सिद्धिरपेक्षते तदर्थम् इमानि सर्वाणि उत्तररूपाणि न भवन्ति इति एतेषाम् उत्तरत्व प्रतिषेधः कात्यायनेन तत्र स्मृतः वर्तते। इदानीमपि अस्माभिः न्यायालये द्रष्टुं शक्यते इति मन्ये। तत्र अहं श्रीकृष्णप्रियानेव अहं प्रार्थयामि, एतादृश उत्तराभासरूपम् उत्तरमपि इदानीं व्यवहारे सम्भवति वा, व्यवहारे दीयते वा, तथा दीयते चेत् किमपि शिक्षा किमपि अस्ति वा तथा इति। अत्र अस्माभिः यत् ज्ञातव्यम् अस्ति ये विषयाः नाम उत्तराभासः यदि दीयते अद्यतन व्यवहारेषु, अद्यतन डिस्प्यूट्स् मध्ये, कोर्ट् मध्ये भवतु, आर्बिट्रेशन् मध्ये भवतु वा, एवं विधाः उत्तराभासाः दृश्यन्त एव। परन्तु किं भवति नाम अद्यतन कार्यालये, अद्यतन न्यायालये किं भवति, तत् स्वीक्रियते, अनन्तरं तस्य परिष्कारार्थं, तस्य अवगमनार्थं महान् कालः भवति। इदानीम् अस्माभिः यदुच्यते एकस्य विवादस्य निष्पत्त्यर्थं
10 वर्षाणि 20 वर्षाणि वा भवन्ति बहुत्र एवं विधाः ये ग्रन्थयः सन्ति उत्तरे ये ग्रन्थयः सन्ति वा पक्षे नाम प्लेंट मध्ये यत् स्पष्टं नास्ति तद् अस्पष्टतां तत्र निवारयितुमेव महान् कालः भवति अवगन्तुं के विषयाः सन्ति अस्य किं तत्र का विवक्षा अस्ति इति सर्वम् अवगन्तुम् इति सर्वं तत्र समीकर्तुमेव महान् कालः अद्यतन न्याय विवादेषु दृश्यते भवति इति अत्र का शिक्षा अस्माकं भवति नाम आरम्भकाले एव नाम यदा उत्तरं दीयते तत्काले एव यदि उत्तराभासस्य निराकरणम् एवं उत्तरं न दातव्यं यदि जड्ज् द्वारा वा यः स्वीकरोति यः लिखति नाम कदाचित् वाक्यरः भवतु वा तत्काले एव एवम् उत्तराभासत्वं यदि न्यक्रियते यदि तस्य तत्र वारणं क्रियते चेत् अस्माकम् इदानीन्तनकाले अपि विवादानां सम्पादनं झटिति एवं नाम जुडिशियसली भवति एफेक्टिव रेजोल्यूशन इन अ टाइमली मैनर संभवति यदि एवं विध उत्तराभासत्वम् इदानीमपि निवार्यते चेत् तेन एवम् उत्तराभासानां लक्षणम् इदानीमपि अस्माकम् अस्ति इति मम अभिप्रायः। धन्यवादाः। इदानीं तत्र अर्थिना आवेदितं प्रत्यर्थिना उत्तरञ्च दत्तं तत्र अधिकारिभेदेन तत्र उत्तरानुसारेण तेन प्रमाणं प्रदर्शनीयम् इति उक्तं। कीदृशं प्रमाणं तत्? प्रमाणं नाम अत्र कतिविधम् इत्येतत् त्रिविधं भवति। लिखितप्रमाणं, भुक्तिः नाम भोगः प्रमाणम् अथवा साक्षिणः प्रमाणम्। एतत् प्रमाणत्रयमपि यदि न भवति तर्हि दिव्यं प्रमाणम् इति उच्यते। दिव्यं प्रमाणं नाम तत्र यदि अयं किमपि प्रमाणं नास्ति, लिखितं वा भुक्तिर्वा साक्षी वा यदि न भविष्यति तर्हि अन्ततो गत्वा तत्र अग्निः अस्ते स्थाप्यते। यदि सः सत्यमेव कथयिष्यति तर्हि सः अग्निः स्वहस्तं न दहति। यदि असत्यं कथयिष्यति तर्हि सः अग्निः स्वहस्तं दहति इति एतादृश प्रमाणानि दिव्यं प्रमाणम् इति प्रमाणानि इति उच्यते। तत् साक्षात् दिव्यप्रमाणं प्रति न गम्यते। तत्र प्रमाणं द्विविधं, मानुषं दैविकम् इति द्विविधमस्ति। तत्र मानुषप्रमाणं मनुष्येनैव प्रमाणानि प्रदर्श्यन्ते, तानि प्रमाणानि लिखितं भोगः साक्षिणः इति। लिखितं प्रमाणं नाम किम् इत्युक्तौ भूमिं दत्वा तत्र निबन्धः लेखनीयः। तत्र पत्रम् इति अस्माभिः यद् उच्यते, डाक्युमेण्टेशन् यद् उच्यते तत् लेखनीयं। तथा लिखित्वा भूमिः दातव्या, तत् लिखितं प्रमाणम् इति उच्यते। भुक्तिर्नाम उपभोगः। बहुकालपर्यन्तम् अत्र सः तस्यामेव भूमौ सः निवसति, प्रायः 20 वर्षाणि अथवा 30 वर्षाणि निवसति चेत् अवश्यं तथैव भूमिः भविष्यति। किमर्थं? केनापि प्रतिषेधः न कृतश्चेत् तथैव भूमिः भवति अवश्यम् इति। अथवा साक्षिणः, तत्र पार्श्वे एतेषां पितरः अत्रैव आसन् अथवा एतेषां पितामहाः अत्रैव आसन् इति केचन कथयन्ति, साक्षिणः कथयन्ति। तत्र साक्षिणः दृष्टसाक्षिणः कृतसाक्षिणः इति द्विविधः। एवं च लिखितं भोगः साक्षिणः इति प्रमाणानि त्रिविधानि भवन्ति अत्र अस्मिन् शास्त्रे, व्यवहारशास्त्रे। इदानीम् अस्माभिः सामान्यतः दार्शनिकैः प्रमाणानि इत्युक्तौ प्रत्यक्षम्, अनुमानम्, उपमानं, शब्दः इति उच्यते। तत्र लिखितं वा भुक्तिर्वा साक्षिर्वा साक्षी वा प्रमाणम् इति। लिखितं नाम तत् शब्द अभिव्यञ्जक स्वरूपमेव तत्र लेखनम् इति उच्यते। तद् लेखनेन अस्माभिः शब्दः स्मर्यते, शब्दस्मरणेन शाब्दबोधः भवति इति कृत्वा शब्दे प्रमाणे लिखितस्य अन्तर्भावः कर्तुं शक्यते।
साक्षी अपि तत्र शब्देनैव सः अर्थं बोधयति इति कृत्वा शब्दद्वारा साक्षिणः अपि प्रमाणत्वं सम्भवति, चिन्ता नास्ति। यद् भोगः कथं प्रमाणं भवति? भोगः शब्दरूपः नास्ति अथवा शब्दं न अभिव्यञ्जयति, कथं तत्र भोगः कस्मिन् प्रमाणे अन्तर्भवति इति काचित् आशंका मिताक्षराकारेण तत्र उत्थापिता। तैरेव समाधानम् उक्तम्। अनुमाने वा अर्थापत्तौ वा अन्तर्भवति इति तैरेव उक्तम्। तत्र अनुमानम् उच्यते, इदं क्षेत्रादिकम् एतत् कर्तृकक्रयादि प्राप्तम्। आसेधः नाम केनापि प्रतिबन्धः न कृतः। आसेधरहितत्वे सति चिरकाल उपभोगयोग्यत्वात् तदीयगृहं यथा चिरकालं सः उपभुङ्क्ते, केनापि प्रतिषेधः न क्रियते चेत् तर्हि तदीयगृहं तेनैव स्वीकृतम् इत्यर्थः। तथैव एतत् क्षेत्रमपि तेन चिरकालम् उपभुज्यते, तत्र केनापि प्रतिबन्धः न क्रियते चेत् तर्हि इदमपि क्षेत्रं तेन वा तत्पित्रा वा तत्पितामहेन वा क्रयादिना प्राप्तं स्यात् इति अनुमीयते। एतत् क्षेत्रपक्षकम् अनुमानम् इति उच्यते। द्वितीयम् अनुमानं भोक्तृपक्षक अनुमानम्। असौ देवदत्तः एकक्षेत्रादिविषयकक्रयादिमान् आसेधरहित चिरकाल उपभोगवत्वात् यथा मैत्रः इत्यनुमानेन तत्र भोक्तरी एतद् क्रयादिमत्वम् अनुमीयते। तथा च उपभोगः यत् प्रमाणं क्रयादिमत्वम् अनुमाय तत्र विषयसिद्धिं करोति इति कृत्वा अनुमाने अन्तर्भवति उपभोगः इति उक्तम्। अथवा अर्थापत्तम् अन्तर्भवति। आसेतरहित चिरकाल उपभोग अन्यथा अनुपपत्या क्रयादिकं सिद्ध्यति कल्प्यते। इदानीं यदि क्रयः अस्माभिः न क्रियते तर्हि अस्माभिः उपभुज्यते चेत् कोऽपि तूष्णीं भविष्यति वा? अवश्यमेव अस्मान् तर्जयति अथवा ततः प्रेषयति, आसेधं करिष्यति। तर्हि अत्र आसेधरहितः सन् चिरकालं सः एतद् भूमिम् उपभुङ्क्ते इत्युक्तौ अवश्यं तत्र क्रयादिकम् अस्माभिः कल्पनीयमस्ति इति प्रमाणं त्रिविधं भवति। लिखितं, भोगः, साक्षी इति। अहम् अत्र कृष्णन् महोदयान् अहं पृच्छामि, एतद् अतिरिच्य किमपि प्रमाणं भवति वा? अथवा अस्माकं शास्त्रे यद् उक्तं प्रमाणं तत्र किमपि तैः नाङ्गीकृतं वा? तथाविध विमर्शः अस्ति वा अत्र? अहं तु विचारयामि यत् इदानीं यानि प्रमाणानि अस्माभिः प्रयुज्यन्ते प्रायः मानुषप्रमाणानि, दिव्यं तु शास्त्रेषु तस्य अवरपक्षत्वमेव स्वीकृतमस्ति। नाम मानुषप्रमाणानि न सन्ति चेदेव दिव्यप्रमाणस्य कदाचित् उपयोगः कर्तुं शक्यते इति शास्त्रेपि उक्तम्। इदानीन्तनकाले तु यावत् शक्यं मानुषप्रमाणानामेव प्रयोगः क्रियते। एवं यानि प्रमाणानि अस्माभिः प्रयुज्यन्ते इदानीन्तन विवादनिष्पादनकाले प्रायः सर्वाण्यपि एतेषु त्रयेषु अन्तर्भवन्ति। नाम शास्त्रक्लुप्त प्रमाणेषु अन्तर्भवन्ति। पुनश्च एवं शास्त्रप्रमाणानाम् अवलोकने अस्माकं कः उपयोगः नाम इदानीं केवलं मेकानिकल् रूपेण प्रमाणानाम् उपयोगः यः क्रियते तत्र कदाचित् अस्य प्रमाणस्य किं स्वरूपं, नाम शब्दप्रमाणं वा कीदृशं प्रमाणम् इदम् इति सर्वं विविच्य कदाचित् प्रयोगः किञ्चित् बुद्धिपुरस्सरं कर्तुं शक्यते यदि शास्त्रस्य प्रमाणविषयस्य चर्चायाः अस्माभिः तत्र अध्ययनं क्रियते चेत् एवम् अस्माकम् उपकारः सम्भवति। इतः परं यः विषयः प्रतिपाद्यते तद् अस्माभिः अवश्यं जागरूकतयापि भाव्यम्, इदानीमपि स्यात् इति चिन्तयामि। परन्तु पश्यन्तु, महर्षिभिः याज्ञवल्क्यैः 2000 वर्षेभ्यः प्रागेव एतादृशविषयः तैः चिन्तितः इत्युक्तौ अस्माकं भारतीयज्ञानपरम्परायाः महत् गौरवं विद्यते इति अहं नित्यप्रचं तत्र अङ्गीकरोमि। अहं बहु आनन्दमपि प्राप्नोमि। पश्यन्तु, अत्र
पश्यतो अब्रुवतो भूमेः हानिः 20 वार्षिकी परेण बुध्यमानायाः धनस्य 10 वार्षिकी इति श्लोकः। इदानीं काचित् मदीया भूमिः वर्तते, तत्र केनचित् आगत्य निवासः कृतः। अहं पश्यामि, परन्तु अहं किमपि न पृष्टवान् अथवा प्रतिषेधं न कृतवान्। कथं मम भूमौ भवान् निवसति? माम् अपृष्ट्वा एव वर्तते तस्यां भूमौ, परन्तु अहं पश्यामि, जानामि, परन्तु मया निषेधः न कृतः। कथम् अत्र भवति भवान्, गच्छतु इतः, अथवा किमपि एकम् अग्रिमेण्ट् स्थापयामः इति किमपि मया नोक्तम्। सः 20 वर्षपर्यन्तं यदि तत्र तिष्ठति, भूमेः हानिः अथवा भूमिवशात् यः लाभः 20 वर्षपर्यन्तं यः लाभः प्राप्तः तत्सर्वं तस्यैव तेन मया पृच्छ्यते चेदपि तेन दातव्यं न भविष्यति इति चिन्तयन्तु। 2000 वर्षेभ्यः प्रागेव एतादृश नियमः तैः महर्षिभिः लिखितः इत्युक्तौ बहु आश्चर्यं। पुनश्च इदानीं मया मदीयं धनं मया गृहे स्थापितं। कश्चन मम प्रकोष्ठे आगत्य स्थितवान्। सः प्रतिदिनं मदीयं धनं स्वीकृत्य व्ययं करोति। अहं 10 वर्षं यावत् न पृष्टवान् इति चेत् तद् धनं मया पुनः प्रष्टुमपि न शक्यते। किमर्थं? सः मदीयं धनं स्वीकरोति इति अहं ज्ञातवान् एव, परन्तु मया तावत्पर्यन्तं तूष्णीं स्थितं खलु। तूष्णीं स्थितम् इति कृत्वा एव तस्य शिक्षणं भवति, हानिः, तथाविध धनस्य हानिः भवति इति अत्र महर्षिभिः प्रतिपाद्यते। कृष्णन् वर्यान् अहं निवेदयामि, एतादृश किमस्ति नियमः इदानीमपि वर्तते वा अस्माकं भारतीय संविधाने? अस्ति एव, यतोहि अड्वर्स् पोसेशन् इति अस्माभिः दृश्यते एव। अनन्तरं लिमिटेशन् अपि अस्ति। अत्र अस्माकं विशिष्य ब्रिटिश् जनानां तत्र विशिष्टा दृष्टिः पतिता 1850 मध्ये इति अस्माभिः ग्रन्थेषु पठित्वा अवगम्यते यत् एतद्वशात् ते किम् उक्तवन्तः, यः भूमौ कार्यं करोति वा भूमिं तत्र कर्षति वा भूमिः तस्यैव भवेत्, एवं कश्चन अभिप्रायः जातः। अनन्तरं यदा ते दृष्टवन्तः यत् भूमेः तत्र विभजनं जातं, लघु लघु भागत्वं जातं भूमेः, अनन्तरं ते स्वयमेव अस्य यः यद् अवगमं ते परिवर्तितवन्तः। नाम एतत् किञ्चित् एकं कङ्करं पायिण्ट् आसीत् लेण्ड् रैट्स् इत्यस्य उपरि। तत्र आङ्ग्लकाले अपि ते अस्यैव 24तमस्य श्लोकस्य एव प्रयोगं भूरि कृतवन्तः। तत्काले यदा ते ब्रिटिश् लास् न स्थापितवन्तः, ते शास्त्रद्वारा स्मृतिद्वारा एव स्वराज्यं चालितवन्तः, यदा तत्काले अस्य प्रयोगं कृतवन्तः। विशिष्य अस्माभिः एतदपि द्रष्टव्यं यत् मिताक्षरा, यतोहि यत् भवद्भिः उक्तं यत् 20 वर्षानन्तरं हानिः भवति इति बहूनां ग्रन्थकाराणां विशिष्य अपरार्कस्य इदं मतमस्ति। परन्तु विज्ञानेश्वर किं मतमासीत् यत् हानिः न भवति इति, केवलं फलहानिः भवति इति विज्ञानेश्वरेण उक्तं। नाम यदि कश्चित् आक्रामकः आगत्य मम भूमौ सः स्व अधिकारं स्थापयति, मम भूमिः इति इदानीन्तनकाले अपि भवत्येव, परन्तु अहं कदाचित् भयवशात् अन्यथा वा अहं स्व तत्र विरोधं न स्थापितवान्, न दर्शितवान् चेदपि अहं 20 वर्षानन्तरमपि आगत्य यदि स्वभूमेः तत्र उपरि अधिकारम् अहं दर्शयामि, मम भूमिः मम पित्रा क्रीतं, मम पितामहेन क्रीतम् इयं भूमिः मम एव अस्ति, मह्यं पुनः दातव्यम् इति यदि अहं 20 वर्षाणाम् अन्तरमपि यदि अहं कथयामि तत्र मिताक्षर मतानुसारं, तत्काले अपि मम अधिकाराः रक्षिताः भवन्ति इति मिताक्षराकारस्य विज्ञानेश्वरः। केवलं 20 वर्षेषु यानि फलानि भुक्तानि, नाम यदि भूमेः कर्षणं कृत्वा तत्र फलादिकं प्राप्तं तेन,
तत् फलम् अहं पुनः न याचितुं शक्नोमि इति मिताक्षराकारस्य अत्र अस्मिन् श्लोके एव तत्र अस्य श्लोकस्य उपरि बहूनां तत्र विदुषां न केवलम् अद्य न केवलं ब्रिटिश् काले न केवलं चालुक्य काले सहस्रवर्षेभ्यः प्राक् विज्ञानेश्वर काले परन्तु भूमेः तत्र आक्रमणं तत्र अड्वर्स् पोसिशन् इति सर्वं तु अस्माकम् इदानीं यथा प्रचलति पूर्वकाले अपि आसीत् अस्य उपरि तत्र महती चर्चा अपि दृश्यते शास्त्रेषु एतादृशचर्चानाम् अवगमः इदानीन्तनकाले अपि विवादानां समाधानार्थम् अस्माकं बुद्धेः विवेकस्य च वर्धनाय तत्र बहु उपयोगकरं भवति इति मम मतम्। अयमपि विषयः अतीव श्लाघनीयः वर्तते अस्माकं भारतीय ज्ञानपरम्परा विषये। पश्यन्तु इदानीम् अहं किञ्चित् निवेदयामि। डिस्ट्रिक्ट् कोर्ट् एकं भवति, ततः परं हैकोर्ट् भवति, ततः परं सुप्रीं कोर्ट् भवति। भवद्भिः डिस्ट्रिक्ट् कोर्ट् मध्ये कश्चन न्यायः जातः, तस्मिन् न्याये भवतां सम्मतिर्नास्ति चेत् भवद्भिः हैकोर्ट् गन्तुं शक्यते। हैकोर्ट् मध्ये कश्चन न्यायः भवद्भिः प्राप्तः, तत्र पुनः सम्मतिर्नास्ति चेत् सुप्रीं कोर्ट् गन्तुं शक्यते। सुप्रीं कोर्ट् मध्ये भवद्भिः यः न्यायः प्राप्तः तत्र सम्मतिर्नास्ति चेत् अवश्यं सा सम्मतिः स्वीकर्तव्या एव भवति। तत्र पुनः विवादः अपील् कर्तुं शक्यते। पुनः तस्मिन् स एव न्यायः मिलिष्यति, तत्र सम्मतिर्वा असम्मतिर्वा अवश्यं स्वीकरणीया एव भवति। तथैव अत्र अयं विषयः एव अत्र प्रतिपादितः। नृपेण अधिकृता पूगाः श्रेणयो अथ कुलानि च पूर्वं पूर्वं गुरु ज्ञेयं व्यवहार विधौ नृणाम्। तत्र प्रथमतः अस्माभिः डिस्ट्रिक्ट् कोर्ट् लेवल् भवति कुलम्, अनन्तरं हैकोर्ट् लेवल् भवति श्रेणी, ततः परं सुप्रीं कोर्ट् लेवल् भवति पूगः। पुनः तदुपरि भवद्भिः अपील् गम्यते चेत् तत्स्थाने भवति राज्ञः सभा। इदानीं कुलं ततः परं तत्र कुले भवद्भिः निर्णयः प्राप्तः, तस्मिन् निर्णये भवतां सम्मतिर्नास्ति चेत् श्रेणी मध्ये गत्वा भवद्भिः अपील् कर्तुं शक्यते। तत्रापि भवतां निर्णये तत्र समाधानं नास्ति चेत् पूगे गत्वा भवद्भिः अपील् कर्तुं शक्यते, तत्र निर्णयः प्राप्तुं। तत्रापि समाधानं नास्ति चेत् राज्ञः सभा या वर्तते तत्र भवद्भिः अपील् कर्तुं शक्यते। तत्र समाधानं नास्ति वा अस्ति वा तदेव स्वीकर्तव्यं, ततः परं किमपि नास्ति। पुनः पूगे आगच्छामि, पुनः श्रेणी मध्ये आगच्छामि, पुनः कुले आगच्छामि इति तु न भवति। तदेव अत्र प्रतिपादितं। पूगाः नाम समूहाः। कः समूहः इत्युक्ते भिन्नजातीनां भिन्नवृत्तीनाम् एकस्थाननिवासिनां ग्रामनगरादयः एव अत्र पूगः इति उच्यते। श्रेणी इत्युक्तौ नानाजातीनाम् एकजातीनाम् एकजातीयकर्मोपजीविनां सङ्घातः समुदायः। तत्र हेडाबुकादीनां ताम्बुलिक कुविन्द चर्मकारादीनां च सङ्घातः यः वर्तते सः श्रेणी इति उच्यते। कुलं नाम अस्माकं कुलं, तत्र अस्माकं ज्ञातीनां समूहः, बन्धूनां समूहः यः वर्तते सः कुलम् इति उच्यते। इदानीम् आदौ अस्मद्गृहे कापि समस्या भवति चेत् अस्माकं गृहे विद्यमानानां ज्येष्ठानां समुदाये एव तद् निवेदयामः। तत्र कश्चन निर्णयः प्राप्यते। तस्मिन् निर्णये समाधानं नास्ति चेत् श्रेणी मध्ये गन्तव्यं, श्रेणी मध्ये समाधानं नास्ति चेत् पूगे गन्तव्यं, पूगेपि समाधानं नास्ति चेत् नृपस्य सभा या वर्तते तत्र गन्तव्यम्। एवं रीत्या तत्र व्यवहारविधिः तत्र प्रदर्शितः। एतदुक्तं भवति नृपाधिकृतैः अथवा नृपस्य सभायां कश्चन व्यवहारः निर्णीतः, तेन च पराजितः, सः कुदृष्टबुद्ध्या यद्यपि असन्तोषः भवति, सः पुनः पूगे वा पुनः श्रेणी वा पुनः कुले वा आगन्तुं न शक्नोति। परन्तु कुलनिर्णीते
श्रेण्यादिगमनं तु सम्भवति। इदं तु अस्मिन् काले अस्माभिः द्रष्टुं शक्यते। हैकोर्ट् मध्ये किमपि समाधानं प्राप्तं चेत् तत्र समाधाने किञ्चित् रुचिः नास्ति चेत् झटित्येव सुप्रीं कोर्ट् मध्ये गत्वा अपील् कुर्वन्ति, तत्रापि स्टे आर्डर् किमपि प्राप्नुवन्ति इति तु प्रतिदिनं वयं तत्र पत्रिकायां पठामः। ये पश्यन्तु, अयम् इदानीं यत् इदानीं यः विषयः अत्र प्रचलति 2000 वर्षेभ्यः प्रागेव याज्ञवल्क्य महर्षि अपि स्वयं कथयति इति न। यद् आचार्य अस्ति तत्रापि युक्तमेदस्ति तदेव कथयिष्यति, स्वयमेव आलोच्य निर्माणं कृतवान् इति नास्ति। याज्ञवल्क्य महर्षेः प्रागेव अयम् आचारः अस्माकं भारतदेशे वर्तते इत्युक्तौ अस्माकं भारतीयानां कियत् गौरवं भवति इति अस्माभिरेव चिन्तनीयम्। एतादृश विषयाः पुनः पुनः अस्माभिः पठनीयः, क्षणैः अस्माभिः विकासः प्राप्तुं शक्यते इति नित्यप्रथम् अहं स्वीकरोमि। मुख्यः विषयः अयमस्ति। इदानीं यः जड्ज् वर्तते अथवा राजा यः वर्तते, छलं निरस्य भूतेन व्यवहारान् नयेत् नृपः, भूतमपि अनुपन्यस्तं हीयते व्यवहारतः। राजा प्रमादाद् अभिहितं परित्यज्य भूतेन वस्तुतत्वानुसारेण व्यवहारान् पश्येत्। व्यवहारस्य समाप्तिपर्यन्तं मध्ये न त्यक्तव्यम्। कदाचित् वस्तुतत्वं केनापि न उपपादितं स्यात्, साक्षी न लभ्येत, प्रमाणं न लभ्येत, तथापि सः कथं सुष्ठु व्यवहारः सम्पादयितुं शक्यते, तदर्थं या सामग्री सम्पादयितुं शक्यते इति राज्ञा एव अत्र अवगत्य तथाविधं तेन प्रयत्नः करणीयः। साक्षी नास्ति, प्रमाणं नास्ति, अतः यद् मया न स्वीक्रियते इति उक्त्वा तूष्णीं न स्थातव्यं, राज्ञा न स्थातव्यं। किं दृष्ट्वा किं योग्यमस्ति इति ज्ञात्वा किं न्यायं भविष्यति इति ज्ञात्वा तेन प्रयत्नः कर्तव्यः इति राज्ञः कृते महान् उपदेशः वर्तते। अस्मिन् काले सर्वैः अथवा राजपदे ये अलङ्कुर्वन्तः तैः सर्वैरपि अयं मार्गः स्वीक्रियते चेत् पामराणाम् अवश्यं न्यायः लभ्यते एव इति। एतत् विषये अहं कृष्णन् वर्यां सम्प्रार्थयामि। इदानीं ये जड्ज् स्थाने वर्तन्ते तेषाम् एतादृश नियमः वस्तुतः वर्तते वा अथवा तैः अभ्यासः क्रियते वा? तथा नियमस्तु वर्तते, अयं तु नियमः श्लाघ्यः एव, परन्तु तादृशः शक्तयः कदाचित् न दृश्यन्ते। नाम एवं बहुत्र अस्माभिः दृश्यते एव इदानीन्तनकाले प्रमाणस्य अल्पत्वात् वा अभावात् तत्र निर्णयाः त्यज्यन्ते एव। तस्मात् प्रमाण अभावात् कदाचित् अभियुक्तः मोचयिष्यते, मोक्ष्यते वा, एवं तत्र अस्माभिः तत्र अनुभूयते एव। तत्र शास्त्रे यद् उक्तमस्ति, यावत् शक्यं नाम वाद प्लेंट मध्ये रिप्लाई मध्ये सत्यम् आनेतव्यम्। एवं साम दान भेद दंड द्वारा कथंचिदपि प्रमाण द्वारा सत्यस्य अन्वेषणं कर्तव्यम्, अनुशीलनं कर्तव्यम्। तत्र नाम इन्सेंटिव् भवति। यदि कश्चित् सत्यं वदति, एकत्र सत्यं वदति चेत् कदाचित् संशित भागे अपि तस्य सत्यत्वं अनुमातुं शक्यते। एवं नियमः अस्ति। यदि क्वचित् एकत्र असत्यं वदति, असत्यस्य यदि प्रमाणं जातं शास्त्रे, यद् अन्यत्रापि श्लोके अस्माभिः द्रष्टुं शक्यते, असत्ये उक्ते सति अन्यत्रापि सन्देहः भवति। यत्र प्रमाणं नास्ति तत्रापि तेन असत्यमेव उक्तम् इति राज्ञा स्वीकर्तुं शक्यते इति एवं नियमः अस्ति। यावत् शक्यं सत्यमेव वक्तव्यम्। असत्यवचनेन महान्तः दण्डाः अपि सन्ति इत्यपि अस्माभिः उक्तं। द्विगुणदण्डत्वं त्रिगुणदण्डत्वम् इति सर्वम् अस्ति। पूर्वमेव तत् यत् प्रतिभू अपि स्थापनीय, नाम डेपोसिट् स्थापनीयम्। अहं यदि प्लेंट करोमि, कश्चित् रिप्लै करोति, द्वाभ्यामपि किञ्चित् धनं राज्ञः सकाशे स्थापनीयं डेपोसिट् रूपेण। यदि मम असत्यत्वं तत्र प्रमाणितं जातं, मम तत् डेपोसिट्
घृतं भवति राज्याय भवति इति सर्वं ये नियमाः आसन् तेन कदाचित् सत्यवादितायाः न कश्चित् निसर्गतया सत्यं न वदति परन्तु सिस्टम् मध्ये ये नियमाः सन्ति ते सत्यं वाचयितुं ते प्रभवः स्युः तादृश नियमाः अस्माभिः अत्र शास्त्रे द्रष्टुं शक्यन्ते इदानीमपि अस्माभिः अनुकरणीयाः इमे विषयाः सन्ति इतोपि बहवः विषयाः वर्तन्ते दुष्टसाक्षिणः पुनः ऋणादानप्रकरणानि इत्यादिकं वर्तन्ते अस्माकं प्राचीनकाले एव कथं एतादृश व्यवहारे सति कथं न्यायः दातव्यः इत्यादि प्रक्रियादिकं वर्तते पुनः मया एतत् समयं स्वीकृत्य यावत् वक्तुं शक्यते तत्सर्वम् अत्र मया यथामति अत्र निवेदितम् अत्र कोऽपि दोषः अस्ति चेत् तत् ममैव किमपि युक्तमस्ति चेत् तत् सर्वम् अस्माकं गुरूणाम् अनुग्रहबलादेव इति उक्त्वा अत्र अवकाशं प्रदत्तवद्भ्यः सर्वेभ्यः अत्र धन्यवादान् समर्पयामि पुनश्च मम कृते अत्र मध्ये मध्ये संशयादिकं यद् जातं तत्सर्वं कृष्णन्वर्याः अत्र मम कृते उपकारं कृतवन्तः तेभ्यः अपि अस्मिन् सन्दर्भे धन्यवादान् समर्पयामि विशेषतः अस्मद्गणस्य कृते बहु धन्यवादाः समर्प्यन्ते इति उक्त्वा सर्वेभ्यः पुनरेकवारं नमस्कारं समर्प्य विरमामि धन्यवादाः धन्यवादाः आचार्याः प्रश्नाः सन्ति चेत् पृच्छन्तु आन्लैन् माध्यमेन सन्ति अथवा ऑफलाइन माध्यमेन अत्र प्रत्यक्षरूपेण ये प्रतिभागिनः सन्ति यदि कुत्रापि जिज्ञासा वा प्रश्नाः सन्ति चेत् पृच्छन्तु तत्र मम एकः प्रश्नः अस्ति यत् अस्तु धन्यवादाः आचार्य मम नाम विनयः इति विनय जी पृच्छन्तु आचार्य बहु सम्यक् निरूपितं भवता मम अयं प्रश्नः अस्ति यदि सः वृद्धिं तत्र यत् स्वीकृतम् अस्ति तदुपरि या वृद्धिः अस्ति तद् दातुं सः समर्थः अस्ति मूलं न ददामि इति स्वस्तात्मना तु नोच्यते सः अंशः अत्र अन्तर्भूतः इति भवद्भिः उक्तं कथं वा सः वक्तुं शक्नोति तथा वक्तुं शक्नोति वा वञ्चनं कर्तव्यम् इति अभिप्रायः अस्ति चेत् अवश्यं कथयिष्यति एव विरुद्धमेव कथयिष्यति तथा आचार्य पुरा या व्यवस्था यथाधुना जजमेंट इति प्राप्यते लिखितरूपेण पुरापि काचन व्यवस्थापत्रं दीयन्ते आसीत् यदि आसीत् एतादृशी व्यवस्था जजमेंट इति वा तर्हि कुत्रापि तत्र लिखितरूपेण प्राप्यते इति मम जिज्ञासा अस्ति मया सम्यक् भवतां प्रश्नः नावगतः यदि पुनरः एकवारम् उच्यताम् यथा अधुना वादानां निर्णयः जजमेंट इति अस्माभिः प्राप्यते न्यायालयेषु तद्वत् काचन लिखितव्यवस्थापत्रं पुरापि आसीत् लिखितरूपेण यदि आसीत् तर्हि अधुना तादृशानि यानि पत्राणि आसन् ते अधुना प्राप्यन्ते न वा इति मम जिज्ञासा वदामि वा वदन्तु यतोहि तत्र प्रायः व्यवहारसभासु यः निर्णयः जातः तत् जयपत्ररूपेण नाम इदानीं जड्ज्मेण्ट् यद् उच्यते तस्य जयपत्रम् इति संज्ञा आसीत् एवं जयपत्रे पूर्वपक्षस्य नाम वादिनः प्रतिवादिनः तत्र फैक्ट्स् इति उक्त्वा तत्र निर्णयस्य मूलं नाम किम् अधिकृत्य निर्णयः क्रियते अन्ततो गत्वा निर्णयस्यापि स्वरूपं नाम सर्वं यथा इदानीं जड्ज्मेण्ट् मध्ये दृश्यते तत् आसीत् इति अस्माभिः अवगम्यते जयपत्रम् इति नाम
केषाञ्चिदेव जयपत्राणां यतोहि ब्रिटिश् आगमनकाले केषुचित् प्रदेशेषु सभा नाम व्यवहारसभायाः व्यवस्था आसीत् विशिष्य दर्भङ्गा प्रदेशे अन्यत्रापि देशे एवं सभानां व्यवस्था आसीत् तासां सभानां कदाचित् इदानीं व्यवहार नाम जयपत्राणि कानिचित् एव लब्धानि मया तु एकमेव पत्रं दृष्टं तिरुहुट् राज्यस्य दर्भङ्गा प्रदेशस्य तत् क्वचित् प्रकाशितं वर्तते अस्माकमपि आग्रहः वर्तते यदि केषाञ्चित् पाण्डुलिपिरूपेण वा अन्यत्र वा क्वचित् रक्षितं वर्तते चेत् तद् शोध विषयार्थं तत्र दातुं शक्यते चेत् तत्र अस्माकं अनुग्रहाय भवति परन्तु जयपत्रं नाम तस्य जयपत्राणि आसन् एकं द्वित्रं वा जयपत्राणि इदानीं दृश्यन्ते नाम प्रमाणरूपेण द्रष्टुं शक्यन्ते अन्यानि अपि स्युः एव तीर्थभुक्तदेशीयः तद् जयपत्रं महामहोपाध्याय सदननिश्चयेन कृतमिति मन्यते तत् प्रकाशितमस्ति तादृशानि अन्यानि अपि एकं जयपत्रं प्रकाशितं वर्तते रमा जॉय्स् जस्टिस् रमा जॉय्स् इत्येतेषां लीगल एंड कॉन्स्टिट्यूशनल हिस्ट्री ऑफ इंडिया तत् पुस्तकस्य अन्तिम पृष्ठेषु तत् जयपत्रं पुनः प्रकाशितं संस्कृतभाषायां प्रकाशितं वर्तते अन्यानि अपि स्युः एव नमांसि आचार्येभ्यः आचार्य मम अन्तिमः प्रश्नः तत्र उत्तराभासेषु अन्यतमम् अस्ति अतिभूरि इति सुवर्णशताभियोगे 200 धारयामि इति तत्र वञ्चनस्य चिन्ता नास्ति खलु आचार्य तत्र कोपस्य आधिक्यं भवति यदि उपरि आरोपणं करोति किम् अयम् एवं रीत्या आरोपणम् एतावदास्यामि गृहीत्वा गच्छ इति वयं कोपेन वदामः खलु तथा आचार्य कोपः मूलं धन्यवादः अस्तु सर्वेभ्यः नमस्काराः आचार्याः अभिनन्दामि सम्यक् आसीत् भवताम् उपन्यासः आचार्याः वर्याः विलोभनीयः कार्यक्रमः युवयोः आचार्ययोः वस्तुतः अयं कश्चन विशिष्टः प्रयोगः एकतः आधुनिकम् अपरतः प्राचीनम् अनयोः अत्र सङ्गमक्षेत्रे सङ्गमः समजनीः मम निवेदनम् एषः इतोपि अस्ति आगामिकाले यदि प्राचीन यथा जयपत्रं वा यत्किमपि यथा न्यायालयचित्रं कथं भवति स्म साम्प्रतिकाले न्यायालये व्यवस्था कथं न्यायाधीश कुत्र उपविशति क्रमः कथं प्रवर्तते तत्र टेक्निकल वर्ड्स यथा भवन्ति प्रोसीजर अथवा प्राड् विभागः पूर्वं यथा साक्षररूपेण दत्तं तत्र त्रयमिति मानुषं तत्र किं भुक्ति दैवं तस्य एकैकम् आधुनिक परिभाषिकं पदं किं भवति इति क्रमेण तस्य डाक्युमेण्ट् यदि दर्शयामः तर्हि अवगमनं बहु सुकरायते तर्हि आगामिकाले एवं प्रयोगं वयं कुर्मः इति मम अभिलाषा अस्ति पवर् पायिण्ट् मध्ये अपि तथैव स्थापयामः विभागं कृत्वा एकतः आधुनिकम् अपरतः प्राचीनं तदा संवादः भवति चेत् अवगमने इतोपि छात्रसुखबोधाय अहं चिन्तयन् अस्मि भूरिशः धन्यवादः पुनरेकवारम् आयोजनपक्षतः धन्यवादः विद्यालयस्य गंगानाथ झा परिसरस्य मान्यान् निदेशकवर्यान् अध्यक्षान् प्रोफेसर दलित कुमार त्रिपाठी महाभागान् निवेदयामि कृपया स्व उद्बोधनेन अस्माकं मार्गदर्शनं कुर्वन्तु इति। नमस्काराः नवीन महोदयेभ्यः अपि च कृष्णन् महोदयेभ्यः सादरं नमस्काराः। इदानीं भवतोः संयुक्तं व्याख्यानम् इत्युक्ते अद्यतनं यद् सत्रमस्ति तत् निदर्शनरूपेण अस्माभिः अनुकरणीयं वर्तते यद् एके पारम्परिकाः विद्वांसः न्यायशास्त्रे मीमांसाशास्त्रे अपि च धर्मशास्त्रे कृतपरिश्रमाः नवीनशरमहोदयाः पुनश्च
सम्मान्याः कृष्णन् महोदयाः कथम् अस्माकं पारम्परिकी व्यवस्था वर्तते अपि च कथम् इदानीन्तनी व्यवस्था वर्तते उभयोः समकाले एव चर्चा अपि च कुत्र कुत्र भेदाः सन्ति के लोपाः सन्ति आधुनिकव्यवस्थायां के च गुणाः सन्ति अपि च किम् इदानीं कर्तुं शक्यते एतत् सर्वं यत् प्रस्तुतं तद् वस्तुतः भाविनी काले अस्माभिः यद् अनुसन्धानं कर्तुम् इष्यते तस्यां दिशि मार्गदर्शनाय भवति। वस्तुतः इदानीम् आधुनिक्यां व्यवस्थायां विलम्बः भवति, अन्येपि केचन लोपाः सन्ति, अपि च न्यायाधीशादीनां नियुक्तिविषये बहवः विवादाः वर्तन्ते, पुनश्च तेषां निर्णयेष्वपि उपरि कोऽपि न भवति, इत्युक्ते सुप्रीं कोर्ट चीफ जस्टिस यदि यत्र अस्ति अपि च हाईएस्ट निर्णय समितिः निर्णयं करोति चेत् तदनन्तरं कोऽपि किमपि तत्र अग्रे विचारयितुं न शक्नोति। इयमपि व्यवस्था विचारणीया। इदानीम् एजुकेटिव् लेजिस्लेटिव् पुनः एतद् न्यायपालिका इति सर्वं भिन्नतया वर्तते, तद्भवतु नाम, किञ्च क्वचित् तु नियुक्तिविषये पुनश्च तेषां गुणविषये तेषां पुनः निर्णयेष्वपि न्यूनातिन्यूनम् अस्माकं देशस्य राष्ट्रपतिः भवति, तस्य सविधे काचित् तादृशी सभा यथा पूर्वं राज्यसभा भवति स्म, तत्र तादृशाः सदस्याः अतीव महत्वपूर्णेषु राष्ट्रीयविषयेषु यत्र अस्माकं संस्कृतेः अस्माकं राष्ट्र रक्षणस्य अस्माकं देशस्य बहवः तथा विषयाः सन्ति, कदाचित् न्यायालयेष्वपि तेषां विषये तथा अवधानं न दीयते यथा अपेक्षितं भवति। अपि च एतेषु विषयेषु राष्ट्रीयस्तरेपि विचाराः प्रवर्तमानाः सन्ति। मन्ये एतादृश विचारणया तत्रापि व्यक्तिपातः भवेत्। मन्ये भवतां व्याख्यानं न केवलम् ऐतिहासिकम् इत्युक्ते इतिहासविषयकम् एवं भवति स्म इति केवलं न, अपि च अत्र भवतोः द्वयोः परस्परं चर्चया किं भवेत् अयं विषयः अस्माकं पुरस्तात् आगतः। अहं भवतोः उभयोरपि मुख्यवक्तॄणाम् अद्यतन मुख्यवक्तॄणां सम्मान्यानां नवीन शर्मा महोदयानाम् अपि च आधुनिक न्यायप्रणाल्यां कथं प्रवर्तमानम् अस्ति अपि च पारम्परिक रूपेण इदानीं कथं प्रवर्तमानम् अस्ति तद् आधुनिकरूपेणापि उभय विद्यायां विशारदानां सम्मान्यानां कृष्णन् महोदयानां कृते कृतज्ञतां विरज। धन्यवादाः। नमस्कारः। नमस्कारः। धन्यवादः। एवं पुनः अहं ये अस्माकमत्र मुख्यवक्तारः आसन् डॉक्टर आर नवीन महाभागाः, एते न्यायशास्त्रे कृतभूरिपरिश्रमाः, एतेभ्यः महोदयेभ्यः पुनः पुनः धन्यता वचांसि व्याहरामि। एवमेव अधिवक्तारः श्रीकृष्णन् वेङ्कटरामन् महोदयाः, एतेभ्यः महोदयेभ्यः विद्वद्भ्यः पुनः पुनः धन्यता वचांसि व्याहरामि। अस्माकं केन्द्रीय संस्कृत विश्वविद्यालयस्य गंगानाथ झा परिसरस्य विद्वद्भ्यः निदेशकवर्येभ्यः पुनः पुनः धन्यता वचांसि व्याहरामि। एवमेव कार्यशालायाः संयोजकेभ्यः प्रोफेसर देवदत्त सरोदे महोदयेभ्यः पुनः पुनः धन्यता वचांसि व्याहरामि। अत्र उपस्थितेभ्यः प्रोफेसर रामकृष्ण पांडे महोदयेभ्यः धन्यवादाः। एवमेव डॉक्टर सुरेश पांडे महोदयेभ्यः अपि धन्यता वचांसि व्याहृत्य अत्र प्रतिभागी ये अस्माकं प्रतिभागिनः सन्ति तेभ्यः अपि धन्यता वचांसि व्याहृत्य अस्य सत्रस्य समापनं क्रियते। पुनः 10 निमेषानन्तरं पुनः सत्रं भविष्यति। अस्तु, धन्यवादाः।
हमारे भारतीय ज्ञान परंपरा की देन है। आपको ये मैं एक सूचना देता हूँ। आप देख सकते हैं भारतीय प्राचीन भारत की दंड व्यवस्था करके एक हिंदी में किताब है, अपनी लाइब्रेरी में भी है, नाग पब्लिशर्स से छपी हुई है और गवर्नमेंट से ही छपी थी, ग्रांटेड से। उसमें आप देख सकते हैं, और ये कोई नई चीज नहीं है। देखिए कितने प्रकार के न्यायालयों की चर्चा हमारे यहाँ हुई। ये आज हमने तो नहीं लिख दिया ना, हम आपने तो नहीं लिख दिया है। ये बहुत प्राचीन काल से व्यवस्था, जब से मानवता का आविर्भाव हुआ, मानव सभ्यता का आविर्भाव हुआ, तब से जब से स्थापित हुई तब से ये समस्याएं हैं। विवाद जो है, अष्टादश विवाद जो है, वो बीज खेत में नहीं होता, क्षेत्र में नहीं होता, सीमा पर विवाद होता है। वो थोड़े सी जमीन के लिए ही विवाद हो जाता है। एक दूसरे की हत्या करने पर उतारू होते हैं, वो केवल सीमा विवाद होता है, वो बीज के लिए नहीं, निर्विवाद है। तो ये सारी अत्यादश विवाद क्या है, ये आज भी जहाँ जज बैठते हैं, हमारे कौटिल्य अर्थशास्त्र में देखिए, मनु याज्ञवल्क्य को पढ़िए, और हमारे यहाँ जो पहले से धर्मशास्त्रकार हैं उनका बड़ा निचोड़ बहुत अच्छा ग्रंथ है, भारतीय प्राचीन भारत की दंड व्यवस्था, उसमें मिल जाएगा। और आज भी हमारे यहाँ कुछ व्याख्यान हुए थे, ये लोग उस समय यहाँ स्टूडेंट थे, तो मोहम्मद हसनैन साहब एक आए थे, हाईकोर्ट के जज थे, इलाहाबाद हाईकोर्ट के, उस बिल्डिंग में हुआ था। उन्होंने ये स्वीकार किया था कि हम आज तक अनभिज्ञ थे, एक व्याख्यान हुआ था यहाँ, कि केवल ये लैंग्वेज का जो ट्रांसलेशन है, वो मूल स्रोत तो यहाँ है, और उसके बाद वो उस पर काफी काम किए, बहुत आगे बढ़े, और वो अभी भी बहुत ऐसे विद्वानों के संपर्क में हैं, कुछ लिख रहे हैं, कुछ कर रहे हैं। तो इसलिए आप लोगों को सहज भाव में वो मिलेगा। और ये सारी व्यवस्था, ये चतुष्पद व्यवहार जो हमारे यहाँ प्रचलित है आज, कि हम कोई रिटर्न कंप्लेंट देते हैं, उसका फिर जिसके अगेंस्ट में देते हैं उसको वो कंप्लेंट भेजा जाता है, फिर वो काउंटर एफिडेविट सबमिट करता है, काउंटर एफिडेविट में फिर उसके बाद प्रक्रिया शुरू होती है। अगर आपने हमारा कुछ लिया है तो मैं कहीं उसको दर्ज करता हूँ, लिखित भाषापात कहते हैं। दूसरा उसका उत्तरपाद होता है, जो उसका जवाब देगा उसको वो भेजा जाता है कि आप पर ये आरोप है, आप अपना पक्ष इसमें लिखित रूप में दीजिए, फिर वो देते हैं। उसके बाद फिर वो क्रिया सिद्धि आती है। वो क्या होता है कि वो साक्ष्य जितने प्रकार के बताए गए, उन साक्ष्यों के आधार पे उसको सुनाया जाता है, भाई आपको सुना जाता है, आपको मौका दिया जाता है। उसमें आपको ये भी नियम है, ये कठोर दंड की व्यवस्था है, आज भी है। सेक्शन 340 के तहत अगर आपने एक भी प्रमाण उसमें गलत लगाया है तो कोर्ट से ही आपको अरेस्ट कर दिया। अगर आपने काउंटर एफिडेविट में कोई भी प्रमाण साक्ष्य जो लगाया लिखित में, उसमें अगर पाया गया कि ये फर्ज है, तो 340 के तहत वहीं अरेस्ट कर लिए जाएंगे आप, और वहीं से जेल चले। तो ये सारी चीजें हमारे यहाँ पहले से हमारे धर्मशास्त्र में स्मृतिकारों ने व्यवस्था की है, और उन चीजों को आज ये हमारी दुनिया को देन है, भारतीय ज्ञान परंपरा का की देन है। जो प्राण विभाग किसको कहते थे, प्राण विभाग का वर्तमान रूप क्या था, तो ये व्यवहार किसको कहते हैं, व्यवहार के कितने भेद होते हैं, ये सारे कंसेप्ट आज भी उसी के अंतर्गत सीमित हैं। केवल भाषा वो दूसरी है, और हम समझ रहे हैं कि हमारे शास्त्र में ये नहीं है, ये कहीं और से आया है। ऐसी बात नहीं। राजा भी अकेले न्याय नहीं करने के लिए अधिकृत, क्योंकि उसमें अकेला व्यक्ति कुछ पूर्वाग्रहग्रस्त हो सकता है, राग दोष से युक्त हो सकता है,